ఆటో తీయండి. पुण्डरीकाक्षं समाह्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः गृहीत्वा ध्यानं कुर्यात्। ॐ त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिस्सेदसादरम् श्रीमहागणाधिपतिं साङ्गो सायुधो सवाहनो शिशिक्यपत्नीपुत्रपरिवारसमेतो अस्कन्नादन्ते प्रचोदयात्। श्रीमहागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि। ॐ गं गणपतये नमः। आवाहयामि आवाहनं समर्पयामि। ॐ गं गणपतये नमः। खचित सिंहासनार्थं पुष्पाक्षतान् समर्पयामि। ॐ गोदराय नमः। विकटाय नमः। ॐ विघ्नराजाय नमः। विनायकाय नमः। ॐ गणाधिपाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय धूमदीपानन्तरं शुद्धाम् आचमनीयान् समर्पयामि। नमस्कुरामि नैवेद्यर्याचनो गृहे लक्ष्मीरास्तस्यामुखेतयामासुकं दर्यामि। श्रीमहागणाधिपतये नमः। समस्त षण्मङ्गलानि भवन्तु। नित्य श्रीविष्णु नित्य षण्मङ्गलानि भवन्तु। महाहृदिबाला नित्यकल्याणशीला भजे श्रीचक्रमध्यस्थाम् दक्षिण उत्तरयोः सदा श्यामा वार्तालि संसेव्या भवानी ललिता नमस्ते। बाला मन्त्रे गणाक्षी मम हृदय सखी मुक्ता भाव प्रचण्डी याली यज्ञोपवीति विकटकटितटी जयदुजा जय ओम ऐं कामेश्वरे प्रचोदयात् बालात् प्रसुन्दरी ज्वलन्तीं वैरोचनीं कर्म फलेषु जुष्टा सुन्दरी देव्ये नमः। गोदामलक्ष्मीर्नाशयाम्य भजन्ते ये सन्तः कचिदरुणामेव भवदलहरी गभीराभिर्वाणरूपमन्नस्य मय श्रीश्रयतां यशः सवित्र्यास्वां सहजननि सञ्चन्ति यं वधोरिभागं समेतमस्यदा सौभाग्यमस्मै दत्तायात् श्रीसरणिभिः दिगं देत्वपदेशादिदुष्पदे ससद्य संक्षोभं नैतिवनित इच्छति लघु किरन्ति मङ्गे रात्रे पार्श्वे नक्षत्र अलाटे तिलकान् धारयाम्युपरि कमलानां तव कलां समर्पयामि। मुकुं भवानि च पदवीं मुकुन्द ब्रह्मेन्द्र स्फुरमुकुट नीराजित पदाम् मकुटं समर्पयामि। वामं वपुरि परिवृत्तेन मनसमरुणाभस्त्रिनयनं कुचाभ्यामानं रङ्कुटिलशिशिचूडालम् श्रीबाला त्रिपुरसुन्दरी देव्यै प्रणगनप्रशिरोधरां तदा हि तत्पादो पञ्चत्वं व्रजति हरिरापोतिविरतिं विनाशं नमः। अलकरणार्थं नानाभरणार्थं पुष्प जपो जल्पस्यल्पं सकलभूतिविद्यै नमः। हरिद्रा चूर्णं समर्पयामि नमः। क्लीं कार्यै नमः। ॐ बालायै नमः। सर्वमङ्गलायै नमः। ॐ बालायै नमः। ह्रीं कार्यै नमः। ॐ बालायै नमः। स्कन्दजनन्यै नमः। ॐ बालायै नमः। अमृतोद्भवायै नमः। ॐ बालायै नमः। मोहिन्यै नमः। ॐ बालायै नमः। परमायै नमः। ॐ बालायै नमः। कामेश्यै नमः। ॐ बालायै नमः। तरुणायै नमः। ॐ बालायै नमः। कलायै नमः। ॐ बालायै नमः। कलावत्यै नमः। ॐ बालायै नमः। मन्त्रिण्यै नमः। ॐ बालायै नमः। मन्त्ररूपिण्यै नमः। ॐ बालायै नमः।
नमः ఓం బాలాయై నమః ॐ सिद्धाय కోపమాగ్రాపయామి ేందురేఖాం శంఖం చక్రం కృపాణం త్రిశిఖమపి హరే ఉద్వహంతీ త్రినేత్రాం సింహస్కంధాదిరూఢావేదో మమావహ విష్ణు అమ్మవారి యొక్క ఉత్సవాల భాగంగా భక్తులు అమ్మవారికి నైవేద్యంగా సమర్పించిన ప్రసాదాల సంఖ్య 262 రకాలు. నమశివాయ. సద్గుష్ట పశూన్మే గోవాయ విపాదో ఏ చతుష్పదః అష్టాసఫాశ్చ ఇహాగ్నే ఏకశఫాః శుభాః సప్రద సభాం మే గోవాయ ఏ చ సభ్యాః సభాసదః తానింద్రియాణి వదః కురు సర్వమాయురుపాశదః कर्पूर निरांतरश्याम निराजनमुखे पुष्पार्घ्यं शूर्पं जय बोलो मे सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्न जगदीश्वरीन्दा मंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते कामेश्वरी च धीमहि तन्नो बाला प्रचोदयात् बालाचन्द्रे देव्यै महावेदोक्षमन्दिव्यं मन्त्रपुष्पाञ्जलिं समर्पयामि एवास्मि सवान् प्रयच्छन्ति तयेन मनस्वन्दे राज्याय देवसो राजा भवति हिरण्यपात्रं मदो पूर्णं ददाति सत्याधानेति गदा ब्रह्मण उपहरति శ్రీ మహాలక్ష్మియట సింగారాలకి మరుదు కాముని తల్లియట మరుదు కోమలాని ఈ చోడి కొడుతనాంచారి చూడరమ్మ సతులాల శోభానాంచారి శోభాని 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 కనసట గంభీరాలకి మరు చల్లదనకి కొలది ब्राह्मणो वै सर्वानेवराः सर्वाभिरेवैनं देवताभिर्भरति ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्याम श्रीलिङ्गाद्यानन्दरायादि सर्वस्तोमोतिरात्रमुत्तममहद्भवति सर्वस्यान्द्रियेन्द्रिये प्रतिष्ठ ఫోటో తీయండి ఇప్పుడు